शिवस्य विवाहः। शरच्चन्द्रिकादेशस्य राजा चन्द्रसेनः राज्ञी चूडामणिः। तयोः अपत्यं न आसीत्। अतः तौ विविधाः पूजाः, व्रतानि, यज्ञयागादीनि, ऋषिमुनीनां सेवां च कृतवन्तौ। अन्ते ताभ्याम् एका सुन्दरी पुत्री प्राप्ता। एषा एव पुत्रत्वेन पोषणीया इति निश्चित्य तौ पुत्रत्वेन एव तां पोषितवन्तौ। राजकुमार्याः नाम मधुमित्रा इति। यद्यपि राजभवने बह्व्यः दास्यः आसन्, तथापि शान्तानामिकायां दास्यां विशेषादरः आसीत् मधुमित्रायाः। यदा मधुमित्रा 5 वर्षीया जाता, तदा तया क्रीडादिनिमित्तं सख्याः अभावः अनुभूतः। अतः आदिनं सा हतोत्साहात् तिष्ठति स्म। तस्याः मनसः तोषणार्थं दासी शान्ता स्वपौत्रस्य शिवस्य बाल्यसहजाः विनोदघटनाः वर्णयति स्म। एतादृशं मधुमित्रा आसक्त्या शृणोति स्म। तदनन्तरं किञ्चित् कालम् उत्साहेन तिष्ठति स्म अपि। एकदा मधुमित्रा शान्ताम् उक्तवती, श्वः भवती आगमनसमये शिवम् अपि आनयतु, आवां सहैव क्रीडिष्यावः इति। यदि पौत्रः शिवः अन्तःपुरम् आनीयेत, तर्हि कोऽपि किमपि वदेत् इति भीतिः शान्तायाः। तथापि राजकुमार्याः अपेक्षां निराकर्तुम् अशक्नुवती सा अनन्तरदिने पौत्रेण शिवेन सहैव अन्तःपुरम् आगतवती। अयम् अंशः केनापि न आक्षिप्तः। मधुमित्रा तु शिवेन सह महता सन्तोषेण क्रीडितवती। तस्याः मुखे आनन्दतरङ्गान् दृष्ट्वा राजा राज्ञी चापि सन्तुष्टौ। ततः आरभ्य शिवः प्रतिदिनम् अपि राजभवनम् आगतवान्। कालः जातः। कदाचित् राज्ञी इतः परं प्राप्तवयस्कायाः पुत्र्याः विवाहः चिन्तनीयः। शिवेन सह तस्याः हासभाषणः सञ्चारादिकं न युज्यते इति चिन्तितवती शिवं सूचितवती यत् भवता राजभवनं प्रति आगमनं न्यूनीकरणीयम् इति। शिवः विषयस्य सूक्ष्मतां जानन् राजभवनं प्रति आगमनं स्थगितवान् एव। शिवस्य अनागमनं ज्ञात्वा राजकुमारी नितरा खिन्ना जाता। दासीनां मुखात् स्वविवाहविषयिणीं चर्चां श्रुत्वा सा शान्ताम् अवदत्, अम्बा, अहं शिवम् एव परिणेतुम् इच्छामि। यदि शिवं परिणेतुम् अहं न शक्नुयाम्, तर्हि सजीवं न तिष्ठेयम् इति। एतत् श्रुत्वा शान्ता दिग्भ्रान्ता। सा जानाति स्म यत् राजकुमारी शिवयोः मध्ये प्रीतिपूर्णः व्यवहारः अस्ति इति। किन्तु राजकुमारी शिवम् एव परिणेष्यामि, न अन्यम् इति वदेत् इति तया स्वप्ने अपि न चिन्तितम् आसीत्। यदि एषः विवाहः प्रचलेत्, तर्हि वरं स्यात् इति तस्याः विचारः। अतः सा बहु विचिन्त्य राजकुमारीम् उक्तवती, सद्यः कालीनस्थितौ भवती शिवं परिणेतुं न अर्हेत् एव। तावदेव न, अयं विवाहप्रस्तावः महते अनर्थाय स्यात्। अतः भवती मातरं वदतु यत् इदानीम् अहं विवाहं न इच्छामि इति। तेन विवाहचिन्तनं किञ्चित् अग्रे सारितं भवेत्। तदभ्यन्तरे कोऽपि परिहारमार्गः स्फुरेत् इति। राजकुमारी एतं प्रस्तावम् अङ्गीकृतवती। मातरं तथैव उक्तवती च। पितामही मुखात् राजकुमार्याः अपेक्षां श्रुत्वा शिवः आनन्दतुन्दिलः जातः। तदा शान्ता पौत्रम् उक्तवती, वत्स, राजकुमारी भवन्तं परिणेतुम् इष्टवती इत्येतावन्मात्रेण भवान् राजकुमारीं परिणेतुं न अर्हति। राजकुमार्याः परिणेतुः काश्चन योग्यताः स्युः एव। राजा भवन्तं स्वयम् आहूय मम पुत्रीं परिणयतु इति यथा प्रार्थयेत्,
तथा करणीयं भवता इति। एतत् श्रुतवतः शिवस्य मुखं गम्भीरं जातम्। धनं शक्तिं योग्यतां च प्राप्य एव प्रत्यागमिष्यामि इति पितामहीम् उक्त्वा तस्याः आशीर्वादं प्राप्य गृहात् निर्गतवान् सः। एकम् अरण्यं प्राप्तं तेन। तत्र कस्यचित् वृक्षस्य अधः डमरुकं हस्तेन गृहीत्वा खेदेन उपविष्टः कश्चन तरुणः तेन दृष्टः। खेदस्य कारणं पृष्टः सः तरुणः अवदत्, मम नाम रागेशः इति। दीर्घकालं यावत् मया कश्चन गुरुः सेवितः। सः मह्यम् एतत् डमरुकं दत्तवान्। किन्तु एतस्य वादनं यः शृणोति सः शिरोवेदनं प्राप्नोति। एतत् वादयन्तं मां जनाः ताडयित्वा ग्रामात् बहिः प्रेषितवन्तः। दौर्भाग्यात् मया वराकम् एतत् प्राप्तम् इति। मित्र, अलं धैर्यच्युत्या कौशलपूर्वकम् उपयुक्तं यत्किञ्चित् वस्तु लाभकरम् एव भवितुम् अर्हति। अतः भवान् मया सह आगच्छतु, आवां भाग्यपरीक्षां करवाव इति अवदत् शिवः। ततः तौ अग्रे गतवन्तौ। किञ्चित् अग्रे यदा गतं तदा कश्चन जनः पङ्कमय्यां भूमौ शीर्षासनशैल्या अधोमुखं स्थित्वा किमपि परिशीलयन् ताभ्यां दृष्टः। यदा सः कार्यं समाप्य उत्थितवान् तदा शिवः तं पृष्टवान्, कः भवान्? भूमौ शिरः निधाय किं वा दृष्टं भवता इति। अहं नेत्रेशः, अहं पृथिवीस्थं निधिम् अभिज्ञातुं शक्नोमि इति अवदत् सः। शिवः आश्चर्येण अपृच्छत्, किं भवता इदानीं निधिः कोऽपि दृष्टः अत्र इति। आम्, शतपदपरिमिते अधोदेशे अत्र अपारं सुवर्णम् अस्ति, किन्तु तस्य प्राप्तिः प्रायः असम्भवः, यतः तावत् अधः खननं न सुलभा साध्यम् इति अवदत् नेत्रेशः। मित्र, उपायेन सर्वं साधयितुं शक्यते, किन्तु तदर्थं योग्यः कालः प्रतीक्षणीयः अस्माभिः। तदस्तु, एषा विशिष्टा शक्तिः कथं प्राप्ता भवता इति अपृच्छत् शिवः। कश्चन मुनिः अरण्ये तपः कुर्वन् आसीत्। कदाचित् ध्यानमग्नः सः अकस्मात् आगतात् व्याघ्रात् मया रक्षितः। ततः सन्तुष्टः मुनिः मह्यम् एतां दिव्यदृष्टिं दत्तवान् इति विवृतवान् नेत्रेशः। एवं तर्हि भवान् अपि मया सह आगच्छतु। सौभाग्यकरक्षणं प्राप्तुं वयं मिलित्वा कार्यं करवाम इति तम् उक्तवान् शिवः। ततः ते त्रयः अग्रे गताः। अग्रे तैः कश्चन धनुर्धारी दृष्टः। तस्य हस्ते क्रीडनसदृशं धनुः आसीत्। वृक्षस्य अधः उपविश्य सः किमपि चिन्तयति स्म। मित्र, का चिन्ता भवतः? किमर्थम् एतत् क्रीडनकसदृशं धनुः गृहीतं भवता? किम् एतेन कोऽपि पक्षी वा मारयितुं शक्यः इति तम् अपृच्छत् शिवः। आकारेण लघु अपि एतत् अपूर्वशक्तिशाली। लक्ष्यम् एकाग्रचित्ततया ध्यात्वा एतस्य धनुषः साहाय्येन यदि बाणप्रयोगः क्रियते तर्हि बलवान् अपि शत्रुः क्षणमात्रेण संहृतः भवेत्। विशिष्टं धनुः एतत् इति अवदत् सः तरुणः। एतत् कथं प्राप्तं भवता? भवतः नाम किम् इति कुतूहलेन अपृच्छत् शिवः। तदा सः धनुर्धारी अवदत्, मम नाम बलेशः इति। कश्चन मान्त्रिकः जनान् वञ्चनया गृहीत्वा दुष्टशक्तेः उपासनार्थं देव्यै बलिरूपेण अर्पयति स्म। अहम् उपायेन तम् एव वञ्चयित्वा देव्यै बलिरूपेण अर्पितवान्। तेन तुष्टा देवी मह्यम् एतत् दिव्यं धनुः दत्तवती, किन्तु एतस्य उपयोगः कथं कदा करणीयः इति मया न ज्ञायते। तदेव चिन्तयन् अत्र उपविष्टः अस्मि इति। अस्तु, तत् अहं सूचयिष्यामि। अस्माभिः सह भवान् अपि आगच्छतु इति उक्तवान् शिवः। बलेशः एतत् अङ्गीकृतवान्।
चत्वारः अपि अग्रे गताः। ततः अनतिदूरे कठोरकर्णः नाम कश्चन नरभक्षकः राक्षसः तैः दृष्टः। तत्प्रदेशे सञ्चरतः जनान् गृहीत्वा भक्षयति स्म सः। युगपच्चतुरः तरुणान् दृष्ट्वा सन्तुष्टः सः तेषां पुरतः आगत्य अतिष्ठत्। शिवः झटिति रागेशस्य हस्तात् डमरुकं स्वीकृत्य वेगेन वादितवान्। कर्णकठोरं तदीयं शब्दं श्रुत्वा राक्षसः शिरोवेदनां प्राप्तवान्। राक्षसेन वादनं स्थगयतु इति सूचितः अपि शिवः ढमरुकवादनं नास्थगितवान्। अन्ते शिरोवेदनां सोढुम् अशक्नुवन् राक्षसः भोः प्राणघातकस्य एतस्य डमरुकस्य वादनं स्थगयतु कृपया, अन्यथा मम शिरः भग्नं भविष्यति। भवतः पादौ गृह्णामि। भवान् यत् वदति तत् करिष्यामि च। कृपया वाद्यवादनं स्थगयतु इति। डमरुकवादनं स्थगयित्वा शिवः राक्षसं सुवर्णनिक्षेपस्थलं दर्शयित्वा अत्र खननं कृत्वा सुवर्णं बहिः आनयतु इति आदिशत्। राक्षसः स्वस्य पूर्णशक्त्याः उपयोगेन खननं कृत्वा सुवर्णराशिम् उपरि आनीय शिवाय अर्पितवान्। शिवः मित्रैः सह राजधानीं गत्वा तं सुवर्णराशिं महाराजाय समर्प्य, एषः सुवर्णराशिः प्रजानां कल्याणाय उपयोक्तव्यः। यदि अपर्याप्ता भवति तर्हि पुनरपि आनीय दातुं वयं सिद्धाः इति निवेदितवान्। राजा चन्द्रसेनः एतत् उपायनं प्राप्य सन्तुष्टः सन् शिवं तन्मित्राणि च सम्मानितवान्। राजभवने विशिष्टातिथिरूपेण तेषां वासार्थं योग्यां व्यवस्थां कल्पितवान् च। अत्रान्तरे प्रतिवेशी राजा श्रीसेनः एकं पत्रं दूतद्वारा प्रेषितवान्। पत्रे लिखितम् आसीत्, भवतः पुत्री मधुमित्रा मम पुत्राय दातव्या। अन्यथा सप्ताहाभ्यन्तरे सेनया सह आगत्य भवन्तं संहृत्य भवद्देशं जित्वा राजकुमारीं बलात् नीत्वा विवाहं निर्वर्तयिष्यामि इति। एतत् पत्रं प्राप्य चन्द्रसेनः भीतः चिन्ताक्रान्तश्च जातः। सः स्वपुत्रीं मधुमित्रां श्रीसेनपुत्राय दातुं न इच्छति स्म। किन्तु श्रीसेनस्य आक्रमणं सम्मुखीकर्तुं तस्य सामर्थ्यम् अपि न आसीत्। श्रीसेनपुत्रः विलासजीवनासक्तः दुराचारः अयोग्यः च आसीत्। अतः चन्द्रसेनः किंकर्तव्यतामूढः जातः। महाराजः स्वसमस्यां पत्नीं पुत्रीं च उक्तवान्। मधुमित्रा शिवं प्रवृत्तं सर्वं निवेदितवती। ततः शिवः राजानम् एकान्ते दृष्ट्वा अवदत्, प्रभो, चिन्तां परित्यज्य युद्धस्य अङ्गीकारं दूतद्वारा सूचयतु भवान्। मम मित्रस्य सकाशे दुष्टनिग्राहकं धनुः अस्ति। मम तु विश्वासः अस्ति यत् तस्य धनुषः साहाय्येन बलवान् अपि शत्रुः अवश्यं निग्रहीतुं शक्यः इति। अतः भवान् युद्धम् उद्घोषयतु, सैन्यं च मया सह प्रेषयतु। शत्रुनिग्रहम् अहं सम्पादयिष्यामि। भवान् निश्चिन्ततया राजभवने एव तिष्ठतु इति। युद्धं घोषितं। सैन्येन सह रणरङ्गं गतवान् शिवः। तस्य हस्ते स्थितम् अल्पाकारं धनुः दृष्ट्वा हस्तिवाहनः श्रीसेनः अट्टहासपूर्वकम् अवदत्, रे मूर्ख, क्रीडनकसदृशेन धनुषा सह किमर्थम् आगतः भवान्? एषा न क्रीडाभूमिः प्रत्युत रणभूमिः इति। शिवस्तु प्रतिवचनं किमपि अनुक्त्वा शान्तेन मनसा देवीं ध्यात्वा एकाग्रचित्ततया श्रीसेनस्य वक्षःस्थलं लक्ष्यीकृत्य बाणं प्रयुक्तवान्। स च बाणः श्रीसेनस्य हृदये लग्नम्। सः गतप्राणः सन् भूमौ अपतत्। रागेशः शत्रुसैन्यं हठात् प्रविश्य डमरुकम् उच्चैः वादितवान्। कठोरकर्णः शत्रुसैनिकान् गृहीत्वा
खादितुम् उद्युक्तः। एतस्मात् कारणतः श्रीसेनसैन्यम् अस्तव्यस्तं जातम्। युद्धस्य वार्ता समाप्ता। राजा चन्द्रसेनः महता वैभवेन शिवमधुमित्रयोः विवाहं निर्वर्तितवान्। श्रीसेनराज्यं शिवाय एव अर्पितवान् च। शिवः स्वमित्राणि मन्त्रिस्थाने नियोज्य शिवसेननाम्ना उत्तमरीत्या राजपरिपालनं कृतवान्। कथा समाप्ता।